तत्प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि तत्पादाम्बोरुभयगता निश्चलावच्चिरस्तम् उपचारापदेशेन कृतानहरहर्मयम् अपचारारिमां सर्वान् क्षमस्व पुरुषोत्तमम् न धर्मनिष्ठोऽस्मि न चात्मवेदी न दत्तिमान्तश्चरणारविन्दे अकिञ्चनो नान्यगतिश्चरण्यः त्वत्पादमूलं शरणं प्रपद्ये भगवदपचार भागवतापचार असख्यापचार रूपनानाविधमन्तापचारान् आरब्धकार्यान् अनारब्धकार्यान् कृतान् करिष्यमाणान् च अशेषतः सर्वान् क्षमस्व। ओम भगवतो बलेन भगवतो वीर्येण भगवतः तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि। भगवान् पवित्रं वासुदेवं पवित्रं तत्पादौ पवित्रं तत्पादोदकं पवित्रम्। ओम तत्सत् सर्वं श्री वासुदेवार्पणमस्तु। नारायणाय गुरु भगवन्नमस्ते भगवन्नमस्ते। श्रीमते रम्यजा मातृ मुनीन्द्राय महात्मने श्रीरंगवासिने भूयात् नित्यश्री नित्यमंगलम्। श्रीमते विष्णुचित्ताय मनोनंदन हेतवे नंदनंदन सौंदर्यै गोदायै नित्यमंगलम्।